आरम्भं करोतु महोदय। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। धन्यवादः महोदय। अस्तु, अहं गृहकार्यं किञ्चित् अनन्तरं दास्यामि। अस्मिन् सप्ताहे किञ्चित् कार्यम् अधिकमस्ति आसीत्। अस्तु, गतकक्षायाः विषये सन्देहाः सन्ति वा, प्रश्नाः सन्ति वा? अहं न आगतवती महोदय गतकक्षायां ध्वनिमुद्रणमपि न श्रुतवती अतः ततः ततः पश्चात् एव अहं प्रष्टुं शक्नोमि। चिन्ता नास्ति, सुलभविषयानेव वयं दृष्टवन्तः। षष्ठी तत्पुरुषः सप्तमी तत्पुरुषः विषयद्वयं दृष्टवन्तः। नमस्ते रोहिणी महोदय। नमस्ते महोदय। षष्ठी तत्पुरुषः, तस्य नियमः कः? षष्ठी तत्पुरुषे पूर्वपदं षष्ठी विभक्ति अस्ति। उत्तरपदं किमपि सुबन्तु। उदाहरणं वदतु। किमपि षष्ठी विभक्ति सुबन्धं चिनोतु। राम, राम रामभक्तः रामस्य भक्तः रामभक्तः, देवस्य आलयः देवालयः इत्यादि। अत्यन्तं सुलभम् अस्ति षष्ठी विभक्ति, षष्ठी तत्पुरुष समासः। सप्तमी तत्पुरुषे नियमः के? सप्तमी तत्पुरुषे पूर्वपदं सप्तमी विभक्ति। केचन पदानि सन्ति। ते के? कानि कानि? not coming into my mind. कस्यापि प्रावीण्यविषये अस्ति। प्रवीण निपुण कुशल इत्यादि सत्यं। सप्तमी and sound negative. उत्तमम् उत्तमं। सप्तमी अपि, सप्तमी तत्पुरुषः अपि सुलभमेव। यथा रोहिणी महोदया उक्तं, प्रथमा क्षम्यतां, पूर्वपदं सप्तमी विभक्तिरूपम् अस्ति। उत्तरपदं प्रवीण, पंडित, कुशल, निपुण, पटु, समर्थ, शूरार्थ शब्दाः भवितुम् अर्हन्ति। तदनन्तरं शौण्ड, धूर्त, कितव एते अपि भवितुम् अर्हन्ति। वीणायां प्रवीण, वीणा प्रवीणा, वेदे पंडितः वेदपण्डितः, काव्ये कुशलः काव्यकुशलः इत्यादि। तावदेव, अत्यन्तं सुलभम् एतदपि अस्ति। एकम् अन्यं विषयं वयं दृष्टवन्तः। यदि किमपि समासे, न केवलं षष्ठी तत्पुरुषः, न केवलं सप्तमी तत्पुरुषः, किमपि
समासे न केवलं तत्पुरुष समास किमपि समासे यदि पूर्वपदम् अस्मद् युष्मद् शब्दौ शब्दयोः एकवचनरूपं भवति चेत् किं भवति हर्ष महोदय? रोहिणी महोदय वदतु वदतु। अस्मत् शब्दं चेत् एकवचनं मत् इति वदामः। युष्मत् शब्दं त्वत् इति वदामः। द्विवचनं अस्मत् अस्मत् एव अस्मत् अस्मत् द्विवचनं बहुवचनम् अस्मत् युष्मत्। उत्तमं। हर्ष महोदय उदाहरणानि वदतु कृपया। उदाहरणानि मम पुत्रः मत्पुत्रः। अस्माकं पुत्रः अस्ति चेत् किं भवति? अस्मत्पुत्रः। अस्मत्पुत्रः। आवयोः पुत्रः अस्ति चेत् अस्मत्पुत्रः। अस्मत्पुत्रः एव। केवलम् एकवचने मम इत्यस्मिन् स्थाने मत् इति आगच्छति। एवमेव युष्मत् गृहं तव गृहमस्ति चेत् किं भवति? त्वत् गृहं। त्वत् गृहं। युवयोः युष्माकं गृहमस्ति चेत् युष्मद् गृहम् एव तिष्ठति। सर्वेषु समासेषु न तु केवलं तत्पुरुषे। अस्तु, अद्य अग्रे सरामः। सङ्गणकं दृश्यते वा? अत्र न दृश्यते वा? दृश्यते महोदय। धन्यवादः। अस्तु, अद्य पञ्चमी तत्पुरुषसमासस्य विषये किञ्चित् ज्ञानं प्राप्नुमः। राजश्री महोदय कृपया पठतु। पञ्चमी तत्पुरुषसमासः पञ्चमी विभक्त्यन्तं भय भीत भीति भी शब्दैः समस्यते। पञ्चम्यन्तं सुबन्तं पूर्वपदं प्लस भय भीत भीति भी उत्तरपदं प्रथमा विभक्त्याम्। सर्वेषु सामान्य तत्पुरुषेषु प्रथमा तत्पुरुषं विहाय द्वितीया तत्पुरुषम् आरभ्य सप्तमी तत्पुरुषं पर्यन्तं पूर्वपदं तत्तत् विभक्त्यन्तं रूपं भवति। द्वितीया तत्पुरुष अस्ति चेत् द्वितीया विभक्त्यन्तं भवति। सप्तमी अस्ति चेत् सप्तमी विभक्त्यन्तम्। एवमेव पञ्चमी तत्पुरुष समासे पूर्वपदं पञ्चमी विभक्त्यन्तं भवति। उत्तरपदे एव किञ्चित् परिवर्तनम् आगच्छति। भिन्न भिन्न पदानि सन्ति। पञ्चमी तत्पुरुषे उत्तरपदे भय भीत भीति भी एतानि शब्दानि भवन्ति। उदाहरणं पश्यामः। पठतु महोदय। चोरात् भयं चोरभयम्। चोरात् इति पञ्चमी विभक्त्यन्तं रूपं। भयम् इति सुबन्तं प्रथमा विभक्त्यन्तं। ते द्वयोः योजनेन चोरभयम् इति भवति। एतत् किं भवति? व्याघ्रात् भीतः व्याघ्रभीतः। व्याघ्रभीतः। प्रशान्त महोदय। वृकात् भीतिः। वृकभीतिः। वृकभीतिः। अत्र भय शब्दस्य पर्यायपदानि सन्ति उत्तरपदे। तावदेव।
रोहिणी महोदय। वृक्षिकात् बीः वृक्षिके बीः वृश्चिकभीः। अत्र किमपि वाक्यं रचयतु वृश्चिकभीः उपयुज्य। उद्याने वृक्षिकेभिः अस्ति। हाँ। हाँ, अस्तु। प्रशांत महोदय, गृकभीतिः एतत् उपयुज्य वाक्यं रचयतु। वृक अर्थं जानाति किल? न महोदय, वृकः इत्युक्ते न जानामि। कोऽपि जानाति वा? अग्नि प्रज्वलित वुल्फ् सत्यं। मृगोदरः वुल्फ्। सत्यं। प्रशांत महोदय, वयं वृकोदरः इत्यपि दृष्टवन्तः किल? उपमान उपमानपूर्वक बहुव्रीहि समासे भीमः। यमस्य अपि वृकोदरः इति अस्ति। एवं वा? आम्, सन्ध्यावन्दने यमस्य श्लोकमस्ति, वृकोदराय चित्राय चित्रगुप्ताय वै नमः इति। किमर्थं सः सर्वं खादति इत्यनेन वा? प्रायः तस्य उदरमपि वृकात् सदृशम् अस्ति इति। आम्, सर्वान् खादति। वुल्फ् आङ्ग्लभाषायां वुल्फ् अस्ति महोदय। आम् महोदय। इदानीं कुकुरः वृकभीति। सम्पूर्णं वाक्यं वदतु, सम्यक् वदतु। कुकुरः वृकभीति अस्ति। कुक्कुरस्य कुकुरस्य वृकभीतिः अस्ति। राजश्री महोदय, व्याघ्रभीतः अत्र वाक्यं रचयतु। व्याघ्रभीतः बालकः पाठशालां गतवान्। विल इट् बि करेक्ट्? सत्यं सत्यं। तत्र व्याघ्रभीतः बालकस्य विशेषणमस्ति। व्याघ्रभीतः बालकः धावति प्रायः। धावति। अत्र भीतः तप्रत्ययरूपं, भयम् इति सुबन्तं, भीतिः अपि त भीः, वृश्चिकभीः एतदपि कस्यापि विशेषणमस्ति। वृश्चिकभीः कुक्कुरः धावति किमपि। अत्र किञ्चित् गमनीयम् अस्ति। एतदपि पठतु राजश्री महोदय। पञ्चमी तत्पुरुषसमासः। एतेष्वपि उत्तरपदं भयादिषु अन्यतमं भवेत्, न अन्यत्। एतत् पुस्तके अस्ति, समासः इत्यस्मिन् पुस्तके अस्ति। वाक्यस्य अर्थः कः? एतेषु अपि उत्तरपदं भयादिषु अन्यतमं भवेत्। भयम् इत्यस्य पदस्य समान अन्यतमं भवितुम् अर्हति। भयादिषु अन्यतम समानार्थकपदाः भवितुम् अर्हति। न अन्यत् न भवितुम् अर्हति वा? अन्यपदानि न सन्ति, न भवितुम् अर्हन्ति। अत्र उदाहरणमपि दीयते, पठतु कृपया। चोरात् रक्षितः, चोररक्षितः, चोररक्षितः। चोरात् रक्षितः। अत्र उत्तरपदे भयपदस्य पर्यायपदं नास्ति।
अतः चोररक्षितः इति चोरात् रक्षितः एतत् समासः न भवति, समासं न भवति अत्र। एवमेव व्याघ्रात् त्रातः व्याघ्रत्रातः एतदपि समासः न अस्ति। Just because Purvapadam is a Panchami Vibhakti, Uttarapadam is a Subantam, doesn't automatically entitle it to be a Panchami Tatpurusha Samasaha. Uttarapade Bhaya Shabdasya Paryaya Padani Bhavanti. Agre Patatu. कानिचन अन्यानि पञ्चम्यन्तानि पदानि अपि पञ्चमी तत्पुरुषे भवितुम् अर्हन्ति, परन्तु तानि विरलानि। शिष्टप्रयोगं दृष्ट्वा एव समासः वक्तव्यः। अर्थः कः? अन्यानि भयम् इत्यस्मिन् पदं विहाय अन्यानि पदानि पञ्चमी तत्पुरुषे भवितुम् अर्हति। ते सर्वे अत्र पश्यतु, निर्गतः, जुगुप्सः, पतितः, मुक्तः, एते सर्वे अपेतः। एतत् सर्वं निर्गमनक्रियायाः न जुगुप्सन, निर्गतः, पतितः, मुक्तः, अपेतः, एतत् सर्वं अपेत पदस्य पर्यायपदानि, डिपार्टेड फ्रॉम इत्यर्थे अस्ति। निर्गतः डिपार्टेड फ्रॉम, पतितः फॉलन फ्रॉम, तत्रापि कस्मात् प्रदेशात् गमनं भवति। मुक्तः तदपि, अपेतः सेम एज निर्गतः। अपेत जुगुप्स एतत् अपि उत्तरपदे भवितुम् अर्हन्ति। अस्माकं कोविद पुस्तके एतानि उदाहरणानि न सन्ति। समासः इत्यस्मिन् पुस्तके सन्ति, परन्तु एतानि सर्वाणि विरलानि, वेरी रेर्लि यूस्ड। केवलं ज्ञानार्थम् अत्र दीयते। एकवारं सर्वाणि उदाहरणानि पठतु महोदय। ग्रामात् निर्गतः, ग्राम निर्गतः, अधर्मात् जुगुप्सुः, अधर्म जुगुप्सुः, स्वर्गात् पतितः, स्वर्गपतितः, चक्रात् मुक्तः, चक्रमुक्तः, सुखात् अपेतः, सुखापेतः। अत्र अपि पुनः अपवादः अस्ति, एतत् पठतु। अत्रापि प्रासादात् पतितः, प्रासादपतितः इति समासः न भवति। सो पतितः इति उत्तरपदे अस्ति चेत् पूर्वपदे किमपि पंचमी विभक्त्यन्तं पदं न भवितुम् अर्हति। अत्र स्वर्गात् पतितः, there are only very few of such padas which fall under the category of either apeta or jugupsa. We cannot use any random panchami vibhakti padam with these uttara padani. So prasadat patitaha, prasadapatitaha iti samasah na bhavati. So sishta prayogam društva eva samasah vaktavyaha. So we have to look at what the previous rishis and munis and kavis used, and only those are valid. That is why this particular subcategory is not taught. I have included only for completeness sake. So you can forget about all of this. This is just for Rohini Mahoday, vadatu. महोदय, मया न अवगतं महोदय। प्रथमवाक्यं this one, प्रथमवाक्यं एतेष्वपि उत्तरपदं। so the rule of thumb is for Panchami
रिमेम्बर् पूर्वपदं किमपि पञ्चमी विभक्त्यन्तं सुबन्तम् उत्तरपदं भया and पर्यायपदानि of भया only. That's all. So rakshitaha is not a पर्यायपदम of भया, correct? Same way trata is not a पर्यायपदम of भया. Therefore these are invalid samasas, panchami tatpurusha samasas. That's what it is saying. अस्तु महोदय। अन्ये प्रश्नाः सन्देहाः सन्ति वा अत्र? आं महोदय। जुगुप्सा सारी महोदय तदनन्तरं राममहोदय। महोदय तत्र द्वितीयविषये शिष्टप्रयोगं दृष्ट्वा एव समासः वक्तव्यः। अत्र स्वर्गात् पतितः एव स्वर्गपतितः अतः इतः पूर्वं बहुव्रीहिसमस्तपदे अश्वात् पतितः अश्वपतितः इति उदाहरणवाक्यम् अभ्यासे वाक्यं अस्माभिः दृष्टं किल, तत्र तादृशं न भवितुम् अर्हति। तादृशं भवितुं नार्हति। यदि अश्वात् पतितः अस्माभिः लिखितः अस्ति चेत् तद् अशुद्धम्। अवगतम्। रामु महोदय। अधर्मा जुगुप्सु भयात् पर्यायपदं न। करेक्ट। सो for our understanding, for our level, bhaya and its paryaya padani only are considered. These jugupsa and nirgata etc., they are not paryaya pada of bhaya, but there are handful of such examples. I'm only showing it for completeness sake. Yes, these are not paryaya padas, but they are also there. But they are all panchami tatpurusha. पूर्वपदं पञ्चमी, उत्तरपदं न सुबन्तं, दे आर् आल् पञ्चमी तत्पुरुष। धन्यवादः। अत्रापि जुगुप्सुः इत्युक्ते किं वदामि संस्कृते, अनिष्टता। अनिष्टता भवतु। साधारणतया अहम् अधर्मं न इच्छामि, मम अधर्मस्य अनिष्टा अस्ति इति वयं वदामः, परन्तु अत्र पञ्चमी भवति तदेव किल। तदेव सत्यम्। अत्रापि यदि शिष्टप्रयोगे अधर्मा जुगुप्सुः अस्ति, अतः एव अत्र अस्ति। किमपि अन्यस्य जुगुप्सुः अस्ति चेत् प्रायः तत् भवितुं न अर्हति। जुगुप्सुः नाम किम्? अनिष्टः, इष्टं नास्ति। आङ्ग्लभाषायां किम् अस्ति? डिस्गस्ट्, रिपेलिङ्ग्, तद् इन्ट्यूटिव् नास्ति अत्र। सत्यम्। अवर्षन् अपि अस्ति, सत्यम्। महोदय वदतु रुक्मिणी महोदय। So similar to Ramnarayan Mahodaya's question, so vrikshat patitah api ashuddha. यदि शिष्ट प्रयोगे अस्ति चेत् शुद्धं, नो चेत् अशुद्धम्। ओके। अपेतः इत्युक्ते निर्गतः एव, डिपार्टेड् फ्रम् इत्यर्थे अस्ति। अस्तु, अत्र अभ्यासं कुर्मः। विग्रहवाक्यं वदन्तु हर्ष महोदय। वाली भीतः सुग्रीवः ऋष्यमुख पर्वते अवसत्। वाली भीतः सुग्रीवः ऋष्यमुख पर्वते अवसत्। मूक पर्वते अवसत्। So Vali is Ikaranta Pullingam.
हाँ So, like not हरि Harivat, हरिवत हाँ Harivat. So, Harivat. So, हरे Haroho, है हरे है Harehe. हाँ So, Vali, Valehe, Bhitaha. हाँ। वाले हे भीतः वाले भीतः उत्तमम्। प्रशांत महोदय। आं महोदय। चोरभयेन वयं गृहं कीलयित्वा स्वपिमः। अर्थः कः? चोरभयेन वयं गृहं की न जानामि। अ, वयं चोरात् भयेन हम्म अ, स्वपिमः इत्युक्ते न जानामि महोदय। निद्रां कुर्मः। हाँ, हाँ, निद्रा निद्रां करने से पहले घर का क्या करते हैं? कील डोर द क्लोज द डोर। हाँ, ताला लगाते हैं। ताला। हाँ वी चोरात् लॉक वी लॉक द भयेन। डोर बिफोर हाँ, स्लीपिंग। हाँ किमर्थं? चोरभयेन। चोरभयेन चो चोरात् इट वुड बी द पंचमी। हाँ चोरात् हाँ भयेन पूर्वपदस्य पञ्चमी विभक्तिरूपं चोरात्। हाँ उत्तरपदं किम्? भीत भयेन न न न भय भय एव। अत्र पश्यतु, भय भीता भीति भी। सो एनी ऑफ दोस् फोर। अत्र भय भय अस्ति। हम्म। चोरात् भय चोरात् भयं, परन्तु अत्र विभक्तिः का विभक्तिः वाक्ये? तृतीया तृतीया। सो किं कर्तव्यं? पंच चोरात् भयं पंचमी। चोरात् भयं। हाँ सो हाउ डू यू कन्वर्ट? चोरात् भयात् देन नो नो नो, चोरात् भयं चोर भयं, दट इज प्रथमा विभक्ति एकवचनम। हाउ डू यू कन्वर्ट दैट टू तृतीया इन एनी समासा? येन सह तेन लाइक तेन तेन। तेन सह। नो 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 नो, येन सह तेन सह, दोज आर ऑल बहुव्रीहि समासा। आं महोदय। केवलं तेन। तेन चोरात् भयं विल बिकम चोर भयं। सो चोर भय is the pratipadikam. To get chora bhayena, add tena. आं महोदय। This is for any samasa. Sharadama. महोदय प्रश्नः हम्म अन्यप्रश्नः स्वपिमः हम्म स्वपि स्वप् धातोः स्वपिति उत्तमपुरुष बहुवचन रूपम्। स्वपिति स्वपिति इति स्वपिति स्वपितः स्वप् स्वपिन्ति इति तादृशं स्वपन् स्वप् इति भवतु धातुः अस्ति। अस्तु पश्यामः। नूतनधातु मया दृष्टम् अतः निद्रां कुर्मः, तस्य पर्यायपदम्। स्वपिति स्वपितः स्वपन्ति स्वपिषि स्वपिथः स्वपिथ स्वपिमि स्वपीवः स्वपिमः। धन्यवादः शारदा महोदय। शारदा महोदय अस्ति वा? अस्तु, रुक्मिणी महोदय भवती करोतु।
हनुमान् राक्षसी भीतां सीताम् आश्वासयामास। राक्ष राक्षसीभिः भीता ताम्। ओ उत्तमम्। राक्षसीभ्यः ओ राक्षस राक्षसीभ्यः भिः इत्युक्ते तृतीया। Yeah, yeah. राक्षसीभ्यः भीता ताम्। अनन्तरं रामु महोदय। पापभीतिः मनुष्यं पुण्यकर्माणि प्रवर्तयेत्। कर्मणि पुण्यकर्मणि प्रवर्तयेत्। पापभीतात् न पूर्वपदस्य पञ्चमी विभक्तिरूपं। पूर्वपदं किम्? पापात् पापात् भीता भीतिः भीतिः पापात् भीति पापात् भीतिः पापभीतिः। पापात् भीतिः मनुष्यः पुण्यकर्मं करोति। किमपि अन्यं कारणं न कारणात् न, केवलं पापभीतिकारणात् एव करोति। रामनारायण महोदय। अन्धकारभीः बालिका मातुः हस्तं गृह्णाति। अन्धकारात् भीतिः अन्धकारात् भीः बालिका मातुः हस्तं गृह्णाति। अन्धकारात् भीः, the one who is afraid from darkness एवं चिन्तितव्यम्। अवगतं वा? सर्वेभ्यः प्रश्नाः सन्ति वा अत्र? गृह्णाति is holding, no? आम्, सत्यम्। अस्तु, तावदेव। पञ्चमी तत्पुरुषा अपि सुलभमेव। अग्रे सरामः, अन्वयरचनां कुर्मः। अद्य अस्माकं परीक्षार्थं रघुवंशस्य सर्गात् प्रायः 25 श्लोकाः सन्ति। तेषाम् अन्वयरचनान् करिष्यामः। कः रचयति रघुवंशं? रचयिता कः? कालिदासः। कालिदासस्य भाषा किञ्चित् कठिनमस्ति। प्रथमवारं श्लोकं दृष्ट्वा श्लोकं पठने एव काठिन्यम् अस्ति। मया किमर्थम् एतत् उक्तम्? I'm not trying to scare anybody. अत्र एवमेव अस्ति. So keep that in mind. If you are struggling to understand or struggling to even read the shloka, don't think it's you, it's everybody. Kalidasa has a strong command of Sanskrit. So if you trace from Valmiki Ramayana, Valmiki Ramayane भाषा कथमस्ति? अत्यन्तं सुलभमस्ति। सुलभमस्ति। किमर्थम्? सर्वेभ्यो लिखितवान् सः। सर्वे अपि पठन्तु इति अस्माकं प्रियकारणात्। सत्यम्। आदिकाव्यम् अस्ति। ततः पूर्वं काव्यरूपेण संस्कृतस्य प्रयोगः नास्ति इति ज्येष्ठारः उक्तवन्तः। तदनन्तरं यदि वयं भगवद्गीतां पश्यामः चेत् तत्र भाषा सुलभमेव अस्ति, रामायणम् अपेक्षया कठिनम् अस्ति। इवल्यूशन् अस्ति। कालिदासस्य तदनन्तरम् आगच्छति, तत्र भाषा तु बहु कठिनम् अस्ति।
अत्र सर्वे जानीयुः व्योम पाठशालायाः कोविदः इति एकः कोर्स् अस्ति, सर्वे जानन्ति किल? सत्यम्। सौम्या सौम्यसम्पर्क सौम्या महोदयया अस्ति। अत्र सा दशमपाठे, द्वादशपाठे, चतुर्दशपाठे उत्तमरीत्या परिचयं दत्तवती। दशमपाठे महाकाव्यम् इत्युक्ते किं, तस्य लक्षणानि कानि, रघुवंशस्य अपि उत्तमरीत्या सा परिचयं दत्तवती। कृपया पठन्तु, पश्यन्तु। एवमेव 12 पाठं मध्ये रघुवंशस्य प्रथमश्लोकमस्ति वागर्थाविव सम्पृक्तौ इति। वयं एतत् श्लोकं जानीमः एव। तत्र अन्वयरचनायाः परिचयं ददाति सा। वयं तु अस्य श्लोकस्य अन्वयरचनां कृतवन्तः किल, मालतीवर्गे अस्य श्लोकस्य अन्वयरचनां कृतवन्तः। महोदयायाः अपि अन्वयरचनां पश्यन्तु एकवारम्। अन्तिमे चतुर्दशपाठे मल्लिनाथव्याख्यानं विषये एका सम्पूर्णा कक्षा एव अस्ति। One whole class she spends on मल्लिनाथव्याख्यानं। यथा वयम् अन्वयरचनाद्वारा श्लोकस्य गमनं कुर्मः। केवलम् अन्वयरचना एव न, व्याख्यानं पठित्वा अपि श्लोकस्य अर्थं ज्ञातुं शक्नुमः। In fact, Vyakhyana is considered as the go-to source if there is any doubt. अत्र पंचमी तत्पुरुष किमर्थमस्ति, अत्र अर्जुनस्य विषये पार्थ इति किमर्थम् अस्ति उपयोगम्, एतत् सर्वं भाष्ये अस्ति, नो चेत् व्याख्याने अस्ति। भिन्न भिन्न कविषु व्याख्यानानि सन्ति, भाष्याणि अपि सन्ति। आदिशंकराचार्यस्य भाष्यमपि अस्ति बहुषु विषयेषु। If anybody has any doubts or they want to understand something more, they refer to the bhashyam. Same way for kavya, they refer to vyakhyana. So Mallinatha is not the only one who wrote the vyakhyana for Kalidasa kavyas. Many wrote, but Mallinatha vyakhyanam is considered the standard. So I am not qualified to talk about all those things because I myself am not studied through Mallinatha Vyakhyanam. So please refer to the 14th Patha in Soumya Mahodaya's Kovida course. अस्तु, वयं द्वितीयसर्गस्य प्रथमश्लोकं दृष्ट्वा अत्र अस्माकं परीक्षार्थं कोविदः इत्यस्मिन् पुस्तके एषः प्रथमः श्लोकः। अतः अत्र वयम् आरम्भं कुर्मः। तस्मात् पूर्वम् अन्वयरचनायां कानि सोपानानि कानि? प्रथमं किं कर्तव्यम्? पदविभागः, पदविभागः, तदनन्तरं सामान्यार्थः। यदि वयं श्लोकं दृष्ट्वा सामान्यार्थं वक्तुं शक्नुमः वक्तव्यं, नो चेत् कुत्रापि दृष्ट्वा सामान्यार्थं जानीमः।
किमर्थं सामान्यार्थम् आवश्यकम्? So samasaha could be interpreted correctly. वयं पूर्वस्मिन् वर्गे तु समासस्य विषये न पठितवन्तः, तत्रापि सामान्यार्थं दृष्टवन्तः किल? तत्तु एकं कारणमस्ति। कान्टेक्स्ट् प्रसङ्गं सन्दर्भं किम् अस्ति इति ज्ञानार्थं। तदनन्तरं किं कर्तव्यं? सामान्यार्थं सन्धि विच्छेद तत् पदविभागे एव पदविच्छेदः, पदविभागः, सन्धिविच्छेदः। तदनन्तरम् अन्वयरचना अन्वय अस्ति, व्याकरणांशः व्याकरणांशाः, प्रतिपदार्थः, अन्वयर्थः आकाङ्क्षाक्रमेण अन्वयः। प्रश्नान् पृष्ट्वा एकस्य पदस्य योजनं। तदनन्तरम् अन्वयरचना अन्वयरचना, मिलित्वा लिखितव्यम्। अन्तिमे तात्पर्यम् तात्पर्यम्। अत्र एतानि सोपानानि कानि केषु पुस्तकेषु किञ्चित् क्रमः भिन्नः अस्ति। As long as we have all the steps covered, the krama is slightly different, so don't worry too much about the krama. अद्य कः कर्तुम् इच्छति? मिलित्वा कुर्मः। महोदय, रुक्मिणी महोदय वा? करोतु। अथ प्रजानामधिपः प्रभाते जाया प्रतिग्राहितगन्धमाल्यां वनाय पीतप्रतिबद्धवत्सां यशोधनो धेनुर्मृषेर्मुमोच। भवती एतत् पूर्वं पठितवती वा? Last night I just looked at it. अस्तु। Now, if you already know the Anvaya Rachana for this, then let's try somebody else. If you don't know, then you can do it. No, I just looked at the sloka, Mahodaya. Shlokam. पुनः एकवारं सम्पूर्णं पठतु। अत प्रजानामधिपः प्रभाते जाया प्रतिग्राहितगन्धमाल्यां वनाय पीतप्रतिबद्धवत्सां यशोधनो धेनुमृषेर्मुमोच। अन्तिमं पदं पुनः शनैः पठतु। धेनुमृषेर्मुमोच। धेनुमृषेर्मुमोच। धेनुं ऋषेः मुमोच। धेनुं ऋषेः ऋषेर्मुमोच। उत्तमम्। अत्र सन्दर्भः कः? रघुवंशस्य सन्दर्भः कः? दिलीपः अपुत्रः अस्ति। वसिष्ठं प्राप्य he's asking for a cure, or he's asking what to do. Vasishtha had uktavan Nandinyaha सेवा कुरु इति। ततः दिलीपश्च सभार्यः दिलीपः सभार्यः वसिष्ठाश्रमं गत्वा नन्दिन्याः सेवाम् आरब्धवान्। उत्तमम् उत्तमम्। अत्र वयं प्रायः शिक्षापरीक्षार्थं दिलीपस्य कथां दृष्टवन्तः किल?
तत्र किमर्थं दिलीपस्य पुत्रः न जातः स्मरति वा कोऽपि? कामधेनु इन्द्रं दृष्ट्वा प्रत्यागतवन्तः समये नन्दिनी न नमस्कृतवान्। कामधेनुं न नमस्करोति। कामधेनु वदतु शारदा महोदय। कामधेनुं न प्रार्थितवान्। सत्यम्। अतः सा कुपिता आसीत्। शापं दत्तवती। उत्तमम् उत्तमम्। अत्र रघुः क्षम्यतां दिलीपः तस्य भार्या सुदक्षिणा द्वे अपि नन्दिन्याः सेवां कर्तुं वसिष्ठाश्रमम् आगतवन्तः। नन्दिनी का? कामधेनुः पुत्री कामधेनुः पुत्री। अस्तु। अत्र द्वितीयसर्गे दिलीपस्य कथा अस्ति। रघुवंशे किमस्ति? सम्पूर्ण रघुवंशे किमस्ति? रामचरितं। रामचरितं। रघोः इक्ष्वाकुवंशस्य चरित्रमस्ति। इक्ष्वाकुवंशस्य चरित्रम्। अत्र द्वितीयसर्गे दिलीपस्य कथा अस्ति। कथायां किमस्ति? पूर्वस्मिन् सर्गे दिलीपः सुदक्षिणा वसिष्ठाश्रमम् आगतवन्तः। रात्रिं तत्र रात्रौ तत्र निद्रां कृतवन्तः। तदनन्तरम् अत्र विषयमस्ति। अथ इत्युक्ते व्ययमेव। अथ वयं बहुवारं दृष्टवन्तः तदनन्तरं कस्य अनन्तरं तद् ज्ञातुं पूर्वश्लोकं द्रष्टव्यं। पूर्वस्मिन् श्लोके दिलीपः तस्य भार्या न वसिष्ठाश्रमे स्वपितवन्तः। अथ तदनन्तरं प्रातःकाले किं भवत्? एकवारं पुनः पठतु महोदय। अथ प्रजानामधिपः प्रभाते जाया प्रतिग्राहित गन्धमाल्यां वनाय पीतप्रतिबद्धवत्सां यशोधनो धेनुं ऋषेर्मुमोच। सामान्य अर्थम् अस्ति अत्र। पठतु कृपया। महाराज दिलीपस्य पत्नी सुदक्षिणा प्रातःकाले नन्दिन्याः गन्धपुष्पैः पूजितवती। नन्दिन्याः वत्सः मातुः क्षीरं पीतवान्, अनन्तरं बद्धवान् च। तदनन्तरं दिलीपः धेनुं वनाय मुक्तवान्। अवगतं वा? अवगतं महोदय। सर्वेभ्यः अवगतं वा सामान्य अर्थः? आम्। एकक्षणं महोदय। नन्दिन्याः वत्सः मातुः क्षीरं पीतवान्, अनन्तरं बद्धवान् इत्युक्ते सः एव बध्नाति किल? दिलीपः एव बध्नाति किल? वत्सं बध्नाति। अनन्तरं बद्धवान्। So the Vatsaha doesn't go to the vana with न केवलं नन्दिनी अस्ति, तस्याः वत्सः अस्ति। वत्सः
नन्दिन्यातः क्षीरं पीतवान् तदनन्तरं दिलीपः वत्सस्य बन्धनं करोति तदनन्तरं तदनन्तरं सुदक्षिणा नन्दिन्याः पूजां करोति तदनन्तरं दिलीपः नन्दिनीं वनं आनयति नयति सर्वेभ्यः अवगतं वा इदानीम् आम् आं महोदय परन्तु बद्धवान् इति प्रयोगः प्रायः अशुद्धः वा अशुद्धः निजन्तरूपेण भवितव्यं किल सः वत्सः सः वत्सः क्षीरं बद्धवान् सः मातुः क्षीरं वत्सः मातुः क्षीरं पिबति अनन्तरं दिलीपः तस्य बन्धनं कारयति इति एव अर्थः किल बन्धनं करोति कारयति न अस्तु भवतु अग्रे भवतु पश्यामः बद्धवान् शुद्धं वा अशुद्धं वा अग्रे अहं पश्यामः मिलित्वा पश्यामः महोदय वनाय मुक्तवान् इत्युक्ते किं वनाय मुक्तवान् मुक्तवान् इत्युक्ते रिलीस्ड् वनाय इन् द फारेस्ट् अत्र किञ्चित् प्रयोगः अस्ति एकः वनं गन्तुम् इत्यर्थे वनाय इति उपयुज्यते चतुर्थी विभक्त्यर्थे क्षम्यतां तुमुन् अर्थे चतुर्थी विभक्तेः प्रयोगमस्ति अहम् अग्रे वक्ष्यामि तस्य विषये अस्तु परन्तु अर्थं तु यथा भवत्या उक्तं रिलीज्ड इन् द फारेस्ट इति चिन्तयतु पदविच्छेदं करोतु महोदय अथ प्रधानाम् अधिपः प्रजानाम् अधिपः प्रभाते जाया प्रतिग्राहितगन्धमाल्यां that's a single pradam then vanaya pita pratibadhavatsam यशोधनः धेनुं ऋषेः मुमोच उत्तमम् अथ प्रजानाम् अधिपः प्रभाते जाया प्रतिग्राहितगन्धमाल्याम् एकमेव समस्तपदम् अस्ति अत्र वनाय पीतप्रतिबद्धवत्साम् अत्रापि समस्तपदम् अस्ति यशोधनः धेनुं ऋषेः मुमोच अग्रे सरामः वा सर्वेभ्यः अवगतं वा अत्र अस्तु सन्धिविच्छेदं करोतु प्रभाते वनाय यशोधनः that is a विसर्गसन्धिः उकारादेशः then गुणसन्धि then धेनुं then ऋषेः no धेनुं again it is a रेफादेशः स्वर विसर्ग सन्धि धेनुं ऋषेः तत्र सन्धि अस्ति वा no sandhi there is a sandhi mahoday I'm sorry dhenum rishehe actually no sandhi mahoday there you know rikaranta shabdasya ऋषेः मुमोच अत्र सन्धिः अस्ति वा
अस्ति अस्ति विसर्गसन्धि रेफादेशः न या करेक्ट् विसर्गसन्धि रेफादेशः अत्रापि सन्धि अस्ति किल अनुस्वारसन्धि यशः धनः यशो धनः तत्रापि विसर्गसन्धि उक्तमस्ति यशः धनः यशो धनः महोदय एकः सन्देहः वत्साम् इति दत्तं श्लोके सो सामान्यार्थः इट् शुड् बि वत्सा नन्दिन्याः वत्सा अग्रे अग्रे पश्यामः one at a time, one step at a time. Okay. Then तावदेव किल सन्धिविषये तावदेव अग्रे किं कर्तव्यम् प्रतिपदार्थं व्याकरणं प्रतिपदार्थः ओके अथ अव्ययं प्रजानां पर्यायपदमपि वदतु अथ ततः तदनन्तरम् अस्मिन् सन्दर्भे वसिष्ठगुरोः आश्रमे नयनानन्तरम् अत्र कः समासः अस्ति निशायाम् अनन्तरं निशायाः सवर्णदीर्घसन्धि अपि अस्ति प्रजानाम् ओके प्रजानां प्रजा आकारान्त स्त्रीलिङ्ग प्रजा तासां का विभक्तिः षष्ठी बहुवचनं षष्ठी बहुवचनं पर्यायपदं जनानां सत्यं जनानां सन्ततीनामपि अस्ति प्रजा शब्दस्य पदस्य सन्ततिः इत्यपि एकः अन्यः अर्थः अस्ति अत्र मल्लिनाथव्याख्याने अस्ति किमर्थं कालिदासः प्रजाधिपति इति प्रजा इति पदं उपयोगं कृतवान् राजा प्रजानां विषये पुत्राः इव पालयति सत्यं पिता एव प्रजानां कृते अस्ति जनाः तस्य पुत्राः इति परन्तु अत्र जनानाम् अधिपः किमर्थं न उपयुक्तवान् प्रजानां किमर्थम् उपयुक्तवान् प्रजा जायते इति कः जायते I don't know. अत्र महोदय वदतु रामनारायण सः अन्यप्रजानाम् अधिपः अस्ति परन्तु स्वस्यैव प्रजा नास्ति सत्यम् अत्र कालिदासः एकं हिंट ददाति तस्य प्रजा शीघ्रे आगच्छति इति so just by reading the shloka we'll know he is going to have a praja in his family santatihi in his family so the thing about these shlokas is the great kavis like Kalidasa they are very careful in choosing their padas why did he choose praja so if you read the vyakhyana then we will understand same way if you read Adi Shankaracharya's Bhagavad Gita Vyakhyanam.
Why did he call Arjuna as Partha here and some other name somewhere else? So all those have a meaning. They are not randomly chosen. So at our level, just getting the meaning of the shloka itself is sufficient and it's a great achievement. Parantu yadi agre agre वयं श्लोकस्य आनन्दम् अनुभवितुम् इच्छामः चेत् व्याख्यानं पश्यन्तु पठन्तु महोदय those bhashyam padittum eva yet another bhashyam is आम् Avashyakam. भाष्यं सत्यं तदर्थमेव टिप्पणी इति अस्ति अनन्तरं वार्तिकमपि अस्ति वार्तिकमपि अस्ति Yeah. Even the bhashyam is difficult. Tippani asti, vartikam asti. So, and then of course English translation is there. Again, English translation, whose translation you should read. So somebody who's steeped in the tradition, right? Somebody who just knows Sanskritam superficially and is proficient in English, that is not the English translation we should read. We should read the English translation from people who are in the tradition, from the tradition, who know the ins and outs of different padas and different sandarbhas. Then only will get the right sandarbha context. They have to know Sanskrit, English, and the tradition. अत्र ट्रेडिशन् इति प्राधान्यमस्ति सत्यम् अधिपः अधिपः राजा कीदृशं पदम् अधिपः अकारान्तपुल्लिङ्ग अधिपशब्दः प्रथमा विभक्ति एकवचनम् अधिपतिः स्वामी नायकः एतानि पर्यायपदानि अस्तु अग्रे पठतु प्रभाते प्रभाते प्रभातशब्दः प्रभातशब्दः अकारान्त नपुंसकलिङ्गं वा प्रपुल्लिङ्गं न जानामि सप्तमी एकवचन पर्यायपदानि कानि God, early in the morning. सूर्योदितसमये सूर्योदयसमये प्रातःकाले किं प्रशान्त महोदय उषाकाले उषाकाले वा आं महोदय उषःकाले ब्रह्ममुहूर्ते प्रत्यूषे प्रत्यूषा अपि अस्ति ओ या प्रत्यूषे कालिदासः uses that प्रत्यूषे in दशमसर्गः अहर्मुखे ओ वाव दिनाद अस्माकं समये तु प्रत्यूषा इति बालिकायाः नाम अपि अस्ति किल अहर्मुखे अहर्मुखे Aharmukhe is the beginning, first of the day, the face of the day. Anhaha mukham, aharmukham, dinadau, nishante. Nishante. Nishayaha ante. Ante. Harsha Mahoday, kim asti? Dinasya mukhe, ahar mukhe. Satyam. Dinasya mukhe, satyam. Agre. Jaya प्रतिग्राहित गंधमाल्याम it's a big दीर्घ पदम परंतु जाया प्रतिग्राहित गंधमाल्या शब्दः द्वितीया विभक्ति एकवचनम the meaning is okay jaya इत्युक्ते भार्या भार्या पत्नी प्रतिग्राहित ग्रहणं ग्रहणं ग्रहणम् इत्युक्ते pardon ग्रहणं
Graha is to accept. Angikaranam. ग्राहणम् अत्र ग्राहिता अस्ति, ग्रहीता नास्ति, ग्राहिता अस्ति। कीदृशः प्रयोगः? कर्मणि. कर्मणि No, no, no. Huh? Not. पचति, पाचति, पाचयति। Give it, give, I mean, this is the ditch prayoga. निच् निच् प्रयोगः। ग्रहीत इत्युक्ते कोऽपि ग्रहणं करोति, सः ग्रहीतः। ग्राहित इत्युक्ते To make him accept, make somebody else accept. else, That meaning he just give. So. प्रति प्रति तत्र किं भवति? किम् अस्ति प्रति? Prati. ग्राहिता प्रतिग्राहिता। कोऽपि वदतु प्रति किमर्थी अत्र? ग्राहिता प्रतिग्राहिता। अन्यस्मात् ग्राहितम्। पदस्य कीदृशं पदमस्ति प्रति इति? In return. Towards. उपसर्गः अस्ति किल? Ah. प्रतिग्राहिता। गन्ध वयं जानीमः। Yeah, mala. गन्धः इत्युक्ते Gandha is chandanam. चन्दनस्य माल्या, माल्या, Mala. माला अस्ति। माल्या इत्युक्ते गन्ध. गन्ध नास्ति, गन्ध अन्यं पदमस्ति। माल्या, माला अस्ति, माल्या इत्युक्ते Positive. किमस्ति शारदा महोदय? माल्या इत्युक्ते मालायां भवितुं यत्किमपि अर्हति। माल्या किमपि पुष्पाणि भवेत्, पत्राणि भवेत्, किमपि मालां निर्माणं करणसमये किमपि मालायां वयं स्थापयामः। माल्या द्रव्य. किमपि द्रव्यपदार्थं मालायां किमपि पदार्थं भवितुम् अर्हति, सः माल्यः, नो चेत् सा माल्या। इदानीं सम्पूर्णपदस्य अर्थं किं? कोऽपि अवगतं वा केनापि? The one who accepted the Gandha and Malya given by Bharya. Almost. Her, Dvitiya Vibhakti. ग्राहिता अस्ति। Grahita, she, the one who accepted, no? One who was made to accept. Oh, made to accept, yes. How can you make a cow accept? Okay. Just इत्युक्ते पत्नी। प्रतिग्राहिता, प्रति उपसर्गः, ग्रह इति धातुः निजन्तं प्रयोगमस्ति, अतः ग्राह इति भवति। अन्ते त प्रत्ययः अस्ति। अत्र त्रिषु लिङ्गेषु भवितुमर्हति। प्रतिग्राहितः, प्रतिग्राहिता, प्रतिग्राहितम्। माल्या, झञ् इति एकः प्रत्ययः अस्ति। माला झञ् प्रत्ययनेन माल्यां भवति। माला इति झञ् प्रत्ययनेन माल्या इति भवति। अत्रापि माल्यः, माल्या, माल्यम् इति भवति। सम्पूर्णपदम् आकारान्त स्त्रीलिङ्ग जाया प्रतिग्राहित गन्धमाल्या इति अस्ति। द्वितीया विभक्ति एकवचनरूपम्। अत्र तस्य सामान्य अर्थः अस्ति
पत्न्या सुदक्षिणया गन्धपुष्पादिभिः यस्याः सपर्यां क्रियते ताम्. Oh, it's one big Bahuvrihi. सर्वेभ्यः अवगतं वा पदस्य अर्थम्? महोदय प्रश्नः तत्र माल्या इति पदस्य परिवर्तनं भवान् इतः पूर्वं विवृतवान्, परन्तु तस्य तात्पर्यः किमर्थं माला इति पदस्य तद् केवलं किमपि छन्दस् अनुसृत्य माल्या इति आगच्छति वा? मालाम् इति स्थाने प्रायः छन्दस् तदनुसृत्य एव माला इत्यस्मिन् स्थाने माल्या अस्ति. परन्तु पर्यायपदमेव. पर्यायपदम् एव सत्यं. मालायां किमपि भवितुमर्हति, सा माल्या. सत्यं. But she might have just used all the leaves and flowers and just, offered it instead of making a mala. I don't know. Mala can be anything. Mala is just a garland. You can make a garland from shoes also if you are trying to insult somebody. अस्तु, धन्यवादः. महोदय, सपर्या इत्युक्ते किम्? सपर्या सेवा. पदस्य अर्थं सर्वेभ्यः अवगतं वा? So it is referring to Kamadhenu. Nandini. It's referring to Nandini. So atra Ditya Vibhaktyaam asti. So to whom Sudakshina made to accept a garland and gandha. साधारण भाषया तदर्थम् अस्ति. अवगतम्? हर्ष महोदय अवगतं वा? आं महोदय. प्रशांत महोदय. Yes, like not very clear, but yes. So it's talking about Nandini. So Sudakshina gives Nandini gandha. Gandha is sandalwood and mala. So she to whom she is referring to Nandini. So she जिसको गंधा और माला दिया गया है सुदक्षिणा द्वारा. That's the meaning. अस्तु रुक्मिणी महोदय, धन्यवादः. इदानीम् अन्य कोऽपि करोतु. राजश्री महोदय, भवती करोतु, प्रयत्नं करोतु. वनाय वनम् अकारान्त नपुंसकलिंग वनं शब्दः. वनशब्दः चतुर्थी एकवचनं. पर्यायपदानि कानि? आरण्यः, आरण्याय. आरण्यन अरण्य. अन्यानि पर्यायपदानि कोऽपि वदतु. काननम् अरण्यम् काननम्. अटवी अस्ति, विपिना अस्ति, गहना अस्ति. अस्तु. पीत प्रतिबद्ध वत्साम. पीत प्रतिबद्ध वत्साम. पीत अस्ति. पीत प्रत्ययं वा? प्रत्यय. तत्र धातुः कः? पा धातोः प्रत्ययान्तरूपं पीत. पीतः, पीता, पीतं. प्रतिबद्ध. तदपि प्रत्यय एव. उपसर्गः सत्यं.
प्रति उपसर्गः बद्धः प्रतिबद्धः त प्रत्यय अकारान्त बन्धिति धातुः अस्ति बद्ध इति त प्रत्ययान्तरूपं प्रति इति उपसर्गः बन्ध धातुः हाँ। वत्सां वत्सः न वत्साम् इत्युक्ते वत्सा आकारान्त स्त्रीलिङ्गम् अत्र एवं न एतत् पदमपि नन्दिन्याः विषये अस्ति so how does vatsa become vatsa and refer to not the son but the mother which samasa will give you that no can you ask again I didn't अत्र पीता कः पीतः वत्सः पीतः वत्सः पीतः कः बद्धः वत्सः एव वत्सः एव परन्तु अत्र सम्पूर्णपदं पीतप्रतिबद्धवत्सां नन्दिन्याः विषये द्वितीया विभक्ति एकवचनरूपम् अस्ति so how did the padas individual component padas are pullinga padas how did it start referring to the mother what type of samasa will get you that बहुव्रीहि bahuvri पश्यामः तस्य विग्रहवाक्यं पश्यामः वत्सः गोशिशुः इति पर्यायपदम् आकारान्त स्त्रीलिङ्गपदमस्ति पीतप्रतिबद्धवत्सा इति अस्ति अत्र मातुः विषये अस्ति नन्दिन्याः विषये अस्ति क्षीरपानेन संतृप्तः वत्सकां मातुः विषये अस्ति अत्र she whose son has drunk the milk and is tied her it is referring to her यशोधनः यशोधनः यशः यशोधनः यशस्सन् धनं यस्य धनः यशः यशस् कः समासः तत्र यशोधनः यस्य धनः अस्माभिः न पठितं महोदय न वा यशः धनः यस्य सः यशः धनः परन्तु कर्मधारयः इति भासते किल धनः यशः एव धनः इति यशः एव धनं यस्य सः अत्र धनस्य विषये प्रसङ्गः नास्ति विषये अस्ति अन्यपदस्य प्राधान्यम् अस्ति यशः धनः यस्य सः यशः धनं यस्य सः उत्तमम् अकारान्त पुल्लिङ्ग यशोधन शब्द कीर्तिरूप सम्पद्भरितः इति पुस्तके अस्ति धेनुम् उकारान्त स्त्रीलिङ्ग धेनु शब्दः द्वितीया एकवचनम् अत्र पीतप्रतिबद्धवत्सां जाया प्रतिग्राहितगन्धमाल्यां विशेषणानि सन्ति धेनोः धेनुम् इत्यस्य विशेषणानि सन्ति ऋषेः ऋषिः इकारान्त पुल्लिङ्ग ऋषि शब्दः षष्ठी एकवचनं वा ऋषेय मुमोच ऋषेः मुमोच षष्ठी एकवचनं सत्यं वसिष्ठस्य गुरोः वसिष्ठस्य अन्तिमं पदं मुमोच मुमोच लिट् लकार लिट् लकार इट् मस्ट बी द क्रियापदं मुमोच मोच धातु मुच धातु उत्तमं पुरुषः वचन मुमोच एकवचनं प्रथम नाट् प्रथम मुच धातु प्रथम
प्रथमपुरुषः एकवचनम् उत्तमम् कर्तरि अर्थम् कर्तरि अर्थम् ऋषेः मुमोच मीन्स् मुक्तवान् उक्तवान् उत्तमम् इति भवती लिट्लकारस्य विषये इदानीमपि स्मरति उत्तममस्ति मुच् धातोः लिट्लकारः प्रथमपुरुषः मुक्तवान् उत्सृष्टवान् इति इदानीं समासस्य विग्रहवाक्यं पश्यामः जाया प्रतिग्राहितगन्धमाल्यां कः कर्तुम् इच्छति रामनारायण महोदय भवान् प्रयत्नं करोति वा आम् जाया प्रतिग्राहितगन्धमाल्याम् इति जायया प्रतिग्राहितगन्धमाल्या गन्धमाल्यः यस्याः ताम् अस्तु समासस्य विग्रहवाक्यकरणसमये एकः नियमः अस्ति किल युगपत् करणीयम् अस्तु महोदय जाया प्रतिग्राहित इति प्रथमं स्वीकुर्मश्चेत् जायया प्रतिग्राहित जायया प्रतिग्राहितं जाया प्रतिग्राहितम् इति वक्तुं शक्यते वा प्रतिग्राहितः इति वक्तव्यं वा तत्र वदतु तत्र तिष्ठतु तत् पदं तिष्ठतु अग्रे पश्यतु then we'll come back and see whether it is grahita grahitam or something else अथवा प्रथमं गन्धमाल्या इति स्वीकुर्मश्चेत् इतरेतरद्वन्द्वः गन्धञ्च माल्या च गन्धमाल्या गन्धः च माल्यं च किं भवति न गन्धः च माल्या च किल न वा माल्यं माल्यम् एवं वा अत्र त्रिशु भवति पश्यामः मे बि ऐ एम् राङ्ग् भवान् स्लैड् मध्ये दृष्टवान् तदेव इतरेतरद्वन्द्वः प्रथमं तत्र समस्तपदं किं भवति गन्धमाल्यौ न सीता सीति गन्धमाल्ये अतः माल्यम् इति अस्ति गन्धः च माल्यं च गन्धमाल्ये इतरेतरद्वन्द्वः गन्धमाल्ये प्रथमम् अनन्तरं गन्धमाल्ये अस्ति अनन्तरं प्रतिग्राहितगन्धमाल्ये तत्र प्रतिग्राहित तत्र प्रतिग्राहितगन्धमाल्ये तत्र प्रतिग्राहितः गन्धमाल्ये यस् न प्रतिग्राहित प्रतिग्राहित इति कीदृशं पदं ग्राहित निजन्त न निजन्त सत्यमेव तद् प्रत्ययः कः तप्रत्ययः तप्रत्ययः अतः तृतीया तत्पुरुषे आगच्छति किल न एकं चिन्तयतु रावणः हतः हतः रावणः सेम् थिङ्ग् यदि रावणस्य स्थाने रावणः कुम्भकर्णः अस्ति चेत् किं भवति रावणस्य स्थाने कुम्भकर्ण हतः इति न रावणः हतः रावणः हतरावणः इदानीं रावणः अस्ति कुम्भकर्णः अपि अस्ति हतरावण कुम्भकर्णौ तत्र रावण कुम्भकर्णः
रावणः च कुम्भकर्णः च रावणकुम्भकर्णौ हतः किं भवति? विल इट रिमेन हतः? हतौ हतौ रावणकुम्भकर्णौ। यदि राक्षसाः बहुवचनमस्ति चेत् हताः राक्षसाः हतराक्षसाः। हतौ रावणकुम्भकर्णौ हतरावणकुम्भकर्णौ। प्रतिग्राहित गन्धं प्रतिग्राहितगन्धः प्रतिगन्धमाल्ये अस्ति चेत् किं भवति? प्रतिग्राहिते गन्धमाल्ये। प्रतिग्राहिते गन्धमाल्ये प्रतिग्राहितगन्धमाल्ये। अवगतं वा सर्वेभ्यः? आम्, परन्तु समासस्य नाम प्रतिग्राहिते गन्धमाल्ये। We'll add one step at a time. So far everybody understood? न महोदय, that हतरावणः किं समासः तत्? हतरावणः इत्युक्ते भवती वदतु। वयं दृष्टवन्तः बहुवारं हतरावणः। कोऽपि वदतु, स्मरति वा? तृतीयार्थ बहुव्रीहि, समानाधिकरण बहुव्रीहि। तृतीयार्थ हतः रावणः येन सह हतरावणः। By whom Ravana was killed. So रावणः एकः अस्ति चेत् हतः रावणः हतरावणः रामः। रावणः कुम्भकर्णः द्वौ अपि स्तः। रावणः च कुम्भकर्णः च किं भवति? रावणकुम्भकर्णौ। इतरेतरद्वन्द्व रावणकुम्भकर्णौ। Then will it remain hataha or will it be something else? ययोः न येन रावणकुम्भकर्णौ हतौ। हतौ। अस्तु अस्तु महोदय। राक्षसाः बहुवचनमस्ति चेत् हताः राक्षसाः। वदतु महोदय। प्रतिग्राहिते गन्धमाल्ये यस्य सः वा यस्याः सा वा तद् अनन्तरं यस्याः सा अनन्तरं जाया इति पदस्य मेलनं भवति चेत् प्रायः पञ्चम्यर्थ बहुव्रीहिः पञ्चम्यर्थ तत्पुरुषरूपेण भवति किल। जायायाः प्रतिग्राहित गन्धमाल्ये यस्या जायायाः प्रतिग्राहित गन्धमाल्ये यस्याः ताम्। प्रायः एकम् अन्यं सुलभं रूपमस्ति। प्रथमं गन्धं माल्यं वयं दृष्टवन्तः। गन्धः च माल्यं च गन्धमाल्ये। तत् स्थापयतु। अत्र आगच्छतु। जाया प्रतिग्राहित जायया प्रतिग्राहिते किमर्थं ते? अत्र गन्धमाल्ये अस्ति। जायया प्रतिग्राहिते। अस्तु। कीदृशः समासः? तृतीया तत्पुरुष। तृतीया तत्पुरुष। किं भवति? जाया प्रतिग्राहिते एकं पदमस्ति, गन्धमाल्ये अन्यं पदमस्ति, उत्तरपदमस्ति। पूर्णं पदं कमपि सूचयति, कमपि अन्यं सूचयति, कामपि अन्यां सूचयति, नन्दिन्यां सूचयति। सत्यं। तदर्थं किं करणीयं? तत्र बहुव्रीहिसमासं कर्तव्यम्। अस्तु। जायायाः प्रथम जायायाः प्रतिग्राहिता जाया प्रतिग्राहिता अनन्तरं जाया अनन्तरं जाया प्रतिग्राहिता गन्धमाल्या यस्याः सा ताम्। अस्तु।
अत्र प्रथमम् एतत् स्वीकुर्मः। हम्म। गन्धः च माल्यः च माल्यं गन्धमाल्ये माल्यं च गन्धमाल्ये गन्धमाल्ये इतर द्वन्द्वः अधः एव अस्ति। So this part is done. Malya will come to the ending later. Pratigrahita and Jaya asti. Jayaya Pratigrahita. So first attempt is Jayaya Pratigrahita asti. Jaya Pratigrahita asti. Parantu, what was made to accept by the Jaya? Gandha and Malya. And this is in Dvivachana, Gandha Malya. So this has to be in Ditya. Jaya Pratigrahite. Jaya Pratigrahite. Like Ravana cha Kumbhakarnaha cha will become Ravana Pratigrahite, Jaya Pratigrahite. Karnau. When it was just one, Pata Ravanaha Kumbhakarnau, Ravana Kumbhakarnau asti chet. Hata, what should it be? Hatau, we said, right? So, if the Hata Ravana, Shamita, Kumbhakarnaha, who is it still referring to? Rama. So, Atra Ravana Kumbhakarnaha asti. Ravana Kumbhakarnau iti Dvivachanam asti. Ataha Hata will become Hatau. Same way, Gandhamalye asti. Gandhamalye were Pratigruhite. So the Pratigrahana kriya was done on Gandha and Malya. This is in Dvivachana, so this will become Pratigrahite. Two things were made to accept by Jaya. Jayaya Pratigrahite. Trutiya Tatpurusha. Sarvebhyah avagatam va etat? So now we have two padas, Jaya Pratigrahite and Gandhamalye. We have to get to Jaya Pratigrahita Gandhamalyam, which refers to Nandini. Ataha. So it has to be a Bahuvrihi. Jaya Pratigrahite Gandhamalye Yasyaha Sa. Tam. Yasyaha Sa Tam. Shashti. Shashtyartha Samanadikar. मम भ्रमः सञ्जातः इतः पूर्वं परन्तु तस्य निवारणम् अभवत्। प्रथमं मया जायायाः इति पञ्चम्यर्थम् इति चिन्तितवान्। प्रथमं जायायाः फ्रम् हर् इट् वास् रिसीव्ड् इति मया चिन्तितं, परन्तु प्रतिग्राहणम् इति पदस्य एव निच् इति अस्ति इति कारणात् तस्य निवारणम् अभवत्। अनन्तरं made to receive, not receive. Made to receive by the wife. सत्यं। राजश्री महोदय, अत्र प्रश्नाः सन्ति वा? इदानीं नास्ति महोदय। हर्ष महोदय अवगतं वा? आम् अवगतम्।
प्रश्नः किञ्चित् अभ्यासं करणीयम्। महोदय अस्तु अग्रिमकक्षायां किञ्चित् पुनः तस्य एकवारं पश्यामः अत्र Mहोदय can we have this also in the slide like मया this last one? लिखितमस्ति अत्र I started with Hatha Ravana and Rama, and then I added Ravana and Kumbhakarna, similar to Gandhamalya. Hatha is similar to Pratigrahita. Then I added Bana, Banena Hatha, so Jayaya Pratigrahita. So if you follow this sequence and understand this, understanding this will become very easy. So I put it in the slide at the end. अत्रापि अस्ति अस्य पदस्यापि अस्ति इतरेतरद्वन्द्व प्रथमं तदनन्तरं तृतीया तत्पुरुष तदनन्तरं बहुव्रीहि एकवारं पश्यन्तु अग्रिमसप्ताहे पुनः चर्चां कुर्मः It will take a while to get this. It took me more than a week. महोदय प्रश्नः अन्तिमकक्षात् आरभ्य भवान् तादृशं समासं किञ्चित् पाठयित्वा अनन्तरं रघुवंशस्य श्लोकः पाठयति वा पाठयिष्यति वा? आम् किञ्चित् सुलभं समासं स्वीकरोमि तदनन्तरम् अन्वयरचनां करोमि एवं 25 श्लोकाः सन्ति so we need at least 25 weeks to finish all the Anvaya Rachana. That's at least 6 months. Rajashri Mahoday, Mangalashlokamं karotu, tadanantaram charchaam kurmः. Sarve mute मध्ये भवन्तु कृपया. ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्री गुरुभ्यो नमः हरिः ॐ धन्यवादः धन्यवादः सर्वेभ्यः धन्यवादः धन्यवादः महोदय